संशयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्रीशनैश्चरः देवता, श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। शिरसि कश्यप ऋषये नमः। मुखे अनुष्टुप् छन्दसे नमः। हृदि श्रीशनैश्चरदेवतायै नमः। सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरद प्रशान्तः। कवचम्। शिरः शनैश्चरः पातु फालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। पूरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थदोषान्नाशयते सदा। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीशनिवज्रपञ्जरकवचम्। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं। राजा दशरथस्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमो नीलमयूखाय नीलोत्पलनिभाय च। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयानक। नमः पुरुषगात्राय स्थूलरोमाय वै नमः। नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः। नमः कालाग्निरूपाय कृतान्तक नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। वालीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदायक। अधो दृष्टे नमस्तुभ्यं वपुश्याम नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमो नमः। तपसा दग्धदेहाय नित्ययोगरताय च। नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च पशुपक्षी सरीसृपाः त्वया विलोकिताः सौरे दैन्यमासु व्रजन्ति च। ब्रह्मा शक्रो यमश्चैव ऋषयः सप्ततारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः। देशानगरग्रामाश्च द्वीपाश्चैवात्रयस्तथा रौद्रदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात्। प्रसादं कुरु मे सौरे वराथेऽहं तवाश्रितः। सौरे क्षमस्वापराधं सर्वभूतहिताय च। इति दशरथकृत श्रीशनैश्चरस्तोत्रम्। ॐ श्रीशनैश्चरसहस्रनामस्तोत्रम्। अस्य श्रीशनैश्चरसहस्रनामस्तोत्रमहामन्त्रस्य काश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, संबीजं, नं शक्तिः, मं कीलकं, शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् चापासनो गृध्रधरस्तु नीलप्रत्यङ्मुखकाश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च शौरिः। नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिप्रसन्नः। स्तोत्रम्। ॐ अमिताभाष्यघहर अशेषदुरितापः अघोररूपोऽतिदीर्घकायोऽशेषभयानकः अनन्तो अन्नदाता च स्वत्थमूलजपे प्रियः अतिसम्पत्प्रदो मोघ अन्यस्तुत्या प्रकोपितः अपराजितो द्वितीय अतितेजो भयप्रदः अष्टमस्थोऽञ्जननिभ अखिलात्मार्कनन्दनः अतिदारुणाक्षोभ्य अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्टमथनोमरपूजितः अनुग्राह्यो अप्रमेया पराक्रमविभीषणः असाध्ययोगो अखिलदोषघ्न अपराकृतः अप्रमेयोऽतिसुखद अमराधिपपूजितः अवलोकात् सर्वनाश अश्वत्थामा द्विरायुधः अपराधसहिष्णुश्च अश्वत्थामसुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववन्द्य अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टाथ वरद आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधदाकरः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्य आत्मा यत्त जगत्त्रयः आत्मनामजपप्रीत आत्माधिकफलप्रदः। आदित्यसम्भवो आर्तिभञ्जनो आत्मरक्षकः। आपद्बान्धव आनन्दरूपो आयुःप्रदोऽपि च। आकर्णपूर्णचापश्च आत्मोद्दिष्टद्विजप्रदः। आनुकूल्यो आत्मरूपप्रतिमादानुसुप्रियः। आत्मा रामो आदिदेवो आपन्नार्तिविनाशनः। इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः। इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः। इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः। इन्दिरारमणप्रेत इन्द्रवंशनृपाचितः। इहामुत्रेष्टफलद इन्दिरारमणार्चितः। इन्द्रियो ईश्वरप्रेत ईषणात्रयवर्जितः। उमास्वरूप उद्बोध्य उशना उत्सवप्रियः। उमादेव्यर्चनप्रेत उच्चस्थोच्चफलप्रदः। उरुप्रकाशो उच्चस्थयोगद उरुपराक्रमः। ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः। ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः। ऋषिप्रोक्तपुराणज्ञ ऋषिभिः परिपूजितः। ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः। लुलितोद्धारको लूतभवपाशप्रभञ्जनः। लोकाररूपको लब्धधर्ममार्गप्रवर्तकः। एकाधिपत्यसाम्राज्यप्रदो येनौघनाशनः। एकपाद्येक एकोनविंशतिमासभुक्तिदः। एकोनविंशतिवर्षदशो येणाङ्कपूजितः। ऐश्वर्यफलदो ऐन्द्र ऐरावतसुपूजितः। ओङ्कारजपः सुप्रेत ओङ्कारपरिपूजितः। ओङ्कारबीजो औदार्यहस्तो औन्नत्यदायकः। औदार्यगुण औदार्यशीलो औषधकारकः। करपङ्कजसन्नद्ध धनुश्च करुणानिधिः। कालः कठिनचित्तश्च कालमेघसमप्रभः। किरीटी कर्मकृत्कारयिता कालसहोदरः। कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः। कालचक्रप्रभेदे च कालरूपे च कारणः। कार्यमूर्तिः कालभर्ता किरीटमकुटोज्ज्वलः। कार्यकारणकालज्ञः काञ्चनाभरतान्वितः। कालदंष्ट्रक्रोधरूपः कराळी कृष्णकेतनः। कालात्मा कालकर्ता च कृतान्तः कृष्णगोप्रियः। कालाग्निरुद्ररूपश्च काश्यपात्मज सम्भवः। कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः। कृष्णगोघृतसुप्रीतः कृष्णगोदधिषुप्रियः। कृष्णगावैकचित्तश्च कृष्णगोदानसप्रियः। कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः। कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः। कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः। कृष्णगोसान्नकामस्य गङ्गास्नानफलप्रदः। कृष्णगोरक्षणस्यासु सर्वाभीष्टफलप्रदः। कृष्णगावप्रियश्चैव कपिलापसुषुप्रियः। कपिलाक्षीरपानस्य सोमपानफलप्रदः। कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः। कृष्णश्च कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः। कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः। कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः। क्रूरचेष्टः क्रूरभावः क्रूरदंशः कुरूपि च। कमलापतिसंसेव्यः कमलोद्भवपूजितः। कामितार्थप्रदः कामधेनुपूजनसुप्रियः। कामधेनुसमाराध्यः कृपायुषविवर्धनः। कामधेन्वैकचित्तश्च कृपराजसुपूजितः। कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः। कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः। कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च। कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः। क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः। खद्योतः खण्डनः खड्गधरः खेचरपूजितः। खरांशुतनयश्चैव खगानां पतिवाहनः। गोसवासक्तहृदयो गोचरस्थानदोषहृत्। गृहरास्याधिपश्चैव गृहराजमहाबलः। गृध्रवाहो गृहपतिर्गोचरो गानलोलुपः। घोरो घर्मो घनतमो घर्मी घनकृपान्वितः। घननीलाम्बरधरो जातिवर्णसंहितः। चक्रवर्तिसमाराध्यश्चन्द्रमत्या समर्चितः। चन्द्रमत्यातिहारी च चराचरसुखप्रदः। चतुर्भुजश्चापहस्तश्चराचरहितप्रदः। छायापुत्रश्चत्रधराश्छाया देवी सुतस्तथा। जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः। जपविध्वस्तविमुखो जम्भारिपरिपूजितः। जम्भारिवन्द्यो जयदो जगज्जनमनोहरः। जगत्त्रयप्रकुपितो जगत्त्राणपरायणः। जयो जयप्रदश्चैव जगदानन्दकारकः। ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिश्शास्त्रप्रवर्तकः। जज्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः। ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः। टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः। टङ्कारकारकश्चैव टङ्कृतोटाम्भदप्रियः। ठकारमय सर्वस्वष्ठकारकृतपूजितः। ढक्कावाद्यप्रीतिकरो डमड्डमरुकप्रियः। डम्बरप्रभवो डम्भो ढक्कानादप्रियङ्करः। डाकिनी शाकिनीभूत सर्वोपद्रवकारकः। डाकिनी शाकिनीभूत सर्वोपद्रवनाशकः। ढकाररूपो ढाम्भीको णकारजपसुप्रियः। नकारमयमन्त्रार्थ नकारैकशिरोमणिः। नकारवचनानन्द नकारकरुणामयः। नकारमय सर्वस्व नकारैकपरायणः। तज्जनीधृतमुद्रश्च तपसां फलदायकः। त्रिविक्रमनुतश्चैव त्रयीमयवपुर्धरः। तपस्वी तपसादग्धदेहास्ताम्राधरस्तथा। त्रिकालवेदितव्यश्च त्रिकालमतितोषितः। तुलोच्चयस्त्रासकरस्तिलतैलप्रियस्तथा। तिलान्नसन्तुष्टमनास्तिलदानप्रियस्तथा। तिलभक्ष्यप्रियश्चैव तिलचूर्णप्रियस्तथा। तिलखण्डप्रियश्चैव तिलापोपप्रियस्तथा। तिलहोमप्रियश्चैव तापत्रयनिवारकः। तिलतर्पणसन्तुष्टस्तिलतैलान्नतोषितः। तिलैकदत्तहृदयस्तेजस्वी तेजसानिधिः। तेजसादित्यसङ्कासस्तेजोमयवपुर्धरः। तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः। तुष्टिदस्तुष्टिकृत्तीक्ष्णस्त्रिमूर्तिस्त्रिगुणात्मकः। तिलदीपप्रियश्चैव तस्य पीडानिवारकः। तिलोत्तमामेनकादीनर्तनप्रिय एव च। त्रिभागमष्टवर्गश्च स्थूलरोमास्थिरस्तथा। स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः। दशरथार्चितपादश्च दशरथस्तोत्रतोषितः। दशरथप्रार्थनाक्लुप्त दुर्भिक्षविनिवारकः। दशरथप्रार्थनाक्लुप्त वरद्वयप्रदायकः। दशरथस्वात्मदर्शी च दशरथाभीष्टदायकः। दोर्भिर्धनुर्धरश्चैव दीर्घश्मश्रुजटाधरः। दशरथस्तोत्रवरदो दशरथाभीप्सितप्रदः। दशरथस्तोत्रसन्तुष्टो दशरथेन सुपूजितः। द्वादशाष्टमजन्मस्थो देवपुङ्गवपूजितः। देवदानवदर्पघ्नो दिनं प्रतिमुनिस्तुतः। द्वादशस्थो द्वादशात्मा सुतो द्वादशनामभृत्। द्वितीयस्थो द्वादशार्क सूनुर्दैवज्ञपूजितः। दैवज्ञचित्तवासी च दमयन्त्या सुपूजितः। द्वादशाब्दन्तु दुर्भिक्षकारी दुःस्वप्ननाशनः। दुराराध्यो दुराधर्षो दमयन्ती वरप्रदः। दुष्टदूरो दुराचारशमनो दोषवर्जितः। दुःसहो दोषहन्ता च दुर्लभो दुर्गमस्तथा। दुःखप्रदो दुःखहन्ता दीप्तरञ्जितदिङ्मुखः। दीप्यमानमुखाम्भोज दमयन्त्या शिवप्रदः। दुर्निरीक्ष्यो दुष्टमात्र दैत्यमण्डलनाशकः। द्विजदानैकनिरतो द्विजाराधनतत्परः। द्विजः सर्वातिहारी च द्विजराजसमर्चितः। द्विजदानैकचित्तश्च द्विजराजप्रियङ्करः। द्विजो द्विजप्रियश्चैव द्विजराजेष्टदायकः। द्विजरूपो द्विजश्रेष्ठो दोषदो दुःसहोऽपि च। देवादिदेवो देवेशो देवराजसुपूजितः। देवराजेष्टवरदो देवराजप्रियङ्करः। देवादिवन्दितो दिव्यतनुर्देवशिखामणिः। देवगानप्रियश्चैव देवदेशिकपुङ्गवः। द्विजात्मजसमाराध्यो ध्येयो धर्मे धनुर्धरः। धनुष्मान् धनदाता च धर्माधर्मविवर्जितः। धर्मरूपो धनुर्देव्यो धनुःशास्त्रात्मचेतनः। धर्मराजप्रियकरो धर्मराजः सुपूजितः। धर्मराजेष्टवरदो धर्माभीष्टफलप्रदः। नित्यतृप्तस्वभावश्च नित्यकर्मरतस्तथा। निजपीडातिहारी च निजभक्तेष्टदायकः। निर्मांसदेहो नीलश्च निजस्तोत्रबहुप्रियः। नलस्तोत्रप्रियश्चैव नलराजसुपूजितः। नक्षत्रमण्डलगतो नमतां प्रियकारकः। नित्याचितपदाम्भोजो निजाज्ञापरिपालकः। नवग्रहवरो नीलवपुर्नलकरार्चितः। नळप्रियानन्दितश्च नळक्षेत्रनिवासकः। नळपाकप्रियश्चैव नळपद्भञ्जनक्षमः। नलसर्वार्तिहारी च नळेनात्मार्थपूजितः। निपाटवी निवासश्च नळाभीष्टवरप्रदः। नळतीर्थसकृत्स्नानः सर्वपीडानिवारकः। नलेशदर्शनस्यातो साम्राज्यपदवीप्रदः। नक्षत्रराश्याधिपश्च नीलध्वजविराजितः। नित्ययोगरतश्चैव नवरत्नविभूषितः। नवधा भज्यदेहश्च नवीकृतजगत्त्रयः। नवग्रहाधिपश्चैव नवाक्षरजपप्रियः। नवात्मा नवचक्रात्मा नवतत्त्वाधिपस्तथा। नवोदनप्रियश्चैव नवधान्यप्रियस्तथा। निष्कण्टको निःस्पृहश्च निरुपेक्षो निरामयः। नागराजाचितपदो नागराजप्रियङ्करः। नागराजेष्टवरदो नागाभरणभूषितः। नागेन्द्रगाननिरतो नानाभरणभूषितः। नवमित्रस्वरूपश्च नानाश्चर्यविधायकः। नानाद्वीपाधिकर्ता च नानालिपिसमावृतः। नानारूपजगत्स्रष्टा नानारूपजनाश्रयः। नानालोकाधिपश्चैव नानाभाषाप्रियस्तथा। नानारूपाधिकारी च नवरत्नप्रियस्तथा। नानाविचित्रवेषाढ्यो नानाचित्रविधायकः। नीलजीमूतसङ्काशो नीलमेघसमप्रभः। नीलाञ्जनचयप्रख्यो नीलवस्त्रधरप्रियः। नीचभाषाप्रचारज्ञो नीचैस्फलफलप्रदः। नानागमविधानज्ञो नानानृपसमावृतः। नानावर्णाकृतिश्चैव नानावर्णस्वरात्तवः। नागलोकान्तवासी च नक्षत्रत्रयसंयुतः। नभादिलोकसम्भूतो नामस्तोत्रबहुप्रियः। नामपारायणप्रीतो नामार्चनवरप्रदः। नामस्तोत्रैकचित्तश्च नानारोगार्तिभञ्जनः। नवग्रहसमाराध्यो नवग्रहभयापहः। नवग्रहसुसम्पूज्यो नानावेदसुरक्षकः। नवग्रहाधिराजश्च नवग्रहजपप्रियः। नवग्रहमयज्योतिर्नवग्रहवरप्रदः। नवग्रहाणामधिपो नवग्रहसुपीडितः। नवग्रहाधीश्वरश्च नवमाणिक्यशोभितः। परमात्मा परब्रह्मा परमैश्वर्यकारणः। प्रपन्नभयहारी च प्रपत्तासुरशिक्षकः। प्रासहस्तपङ्गुपादप्रकाशात्मा प्रतापवान्। पावनः परिशुद्धात्मा पुत्रपौत्रप्रवर्धनः। प्रसन्नात् सर्वसुखदः प्रसन्नेक्षण एव च। प्रजापत्यप्रियकरः प्रणतेप्सितराजदः। प्रजानां जीवहेतुश्च प्राणिनां परिपालकः। प्राणरूपी प्राणधारी प्रजानां हितकारकः। प्राज्ञः प्रज्ञावान् प्रजारक्षणदीक्षितः। प्रावृषेण्यः प्राणकारी प्रसन्नोत्सववन्दितः। प्रज्ञानिवासहेतुश्च पुरुषार्थैकसाधनः। प्रजाकरप्रातिकूल्यः पिङ्गळाक्षप्रसन्नधीः। प्रपञ्चात्मा प्रसविता पुराणपुरुषोत्तमः। पुराणपुरुषश्चैव पुरुहूतप्रपञ्चधृक्। प्रतिष्ठितप्रीतिकरप्रियकारे प्रयोजनः। प्रीतिमान् प्रवरस्तुत्यः पुरूरवसमर्चितः। प्रपञ्चकारी पुण्यश्च पुरुहूतसमर्चितः। पाण्डवादिसंसेव्यः प्रणवः पुरुषार्थदः। पयोदसमवर्णश्च पाण्डुपुत्रातिभञ्जनः। पाण्डुपुत्रेष्टदाता च पाण्डवानां हितङ्करः। पञ्चपाण्डवपुत्राणां सर्वाभीष्टफलप्रदः। पञ्चपाण्डवपुत्राणां सर्वारिष्टनिवारकः। पाण्डुपुत्राद्यचितश्च पूर्वजश्च प्रपञ्चभृत्। परचक्रप्रभेदे च पाण्डवेषु वनप्रदः। परब्रह्मस्वरूपश्च पराज्ञापरिवर्जितः। परात्परपाशहन्ता परमाणुप्रपञ्चकृत्। पातङ्गी पुरुषाकारः परशम्भुसमुद्भवः। प्रसन्नात् सर्वसुखदः प्रपञ्चोद्भवसम्भवः। प्रसन्नः परमोदारः परहंकारभञ्जनः। परः परमकारुण्यः परब्रह्ममयस्तथा। प्रसन्नभयहारी च प्रणतार्तिहरस्तथा। प्रसादकृत्प्रपञ्चश्च पराशक्तिसमुद्भवः। प्रदानपावनश्चैव प्रशान्तात्मा प्रभाकरः। प्रपञ्चात्मा प्रपञ्चोपशमनः पृथिवीपतिः। परशुरामसमाराध्यः परशुरामवरप्रदः। परशुरामचिरञ्जीविप्रदः परमपावनः। परमहंसस्वरूपश्च परमहंससुपूजितः। पञ्चनक्षत्राधिपश्च पञ्चनक्षत्रसेवितः। प्रपञ्चरक्षितश्चैव प्रपञ्चस्य भयङ्करः। फलदानप्रियश्चैव फलहस्तः फलप्रदः। फलाभिषेकप्रियश्च फल्गुनस्य वरप्रदः। पुटच्छमितपापौघः फल्गुनेन प्रपूजितः। फणिराजप्रियश्चैव फुल्लाम्बुजविलोचनः। बलिप्रियो बलिबभ्रुर्ब्रह्मविष्णीशक्लेशकृत्। ब्रह्मविष्णीशरूपश्च ब्रह्मशक्रादिदुर्लभः। वासदस्याप्रमेयाङ्गो बिभ्रत्कवचकुण्डलः। बहुश्रुतो बहुमतिर्ब्रह्मण्यो ब्रह्मणप्रियः। बलप्रमथनो ब्रह्मा ब्रह्मरूपो बहुप्रदः। बालार्कद्युतिमान् बालो बृहद्वक्षो बृहत्तनुः। ब्रह्माण्डभेदकृच्चैव भक्तसर्वार्थसाधकः। भव्यो भोक्ता भीतिकृच्च भक्तानुग्रहकारकः। भीषणो भैक्षकारी च भूसुरादिसुपूजितः। भोगभाग्यप्रदश्चैव भस्मीकृतजगत्त्रयः। भयानको भानुसूनुर्भूतिभूषितविग्रहः। भास्वद्रतो भक्तिमतां सुलभो भ्रकुटीमुखः। भवभूतगणैस्तुत्यो भूतसङ्घसमावृतः। भ्राजिष्णुर्भगवान् भीमो भक्ताभीष्टवरप्रदः। भवभक्तैकचित्तश्च भक्तिगीतस्तवोन्मुखः। भूतसन्तोषकारी च भक्तानां चित्तशोधकः। भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः। भूतिदो भूतिकृद्भोज्यो भूतात्मा भुवनेश्वरः। मन्दो मन्दगतिश्चैव मासमेव प्रपूजितः। मुचुकुन्दसमाराध्यो मुचुकुन्दवरप्रदः। मुचुकुन्दाचितपदो महारूपो महायशाः। महाभोगी महायोगी महाकायो महाप्रभुः। महेशो महदैश्वर्यो मन्दारकुसुमप्रियः। महाक्रतुर्महामानी महाधीरो महाजयः। महावीरो महाशान्तो मण्डलस्थो महाद्युतिः। महासुतो महोदारो महनीयो महोदयः। मैथिली वरदायी च मार्ताण्डस्य द्वितीयजः। मैथिली प्रार्थनाक्लुप्त दशकण्ठशिरोपहृत्। मरामरहराराध्यो महेन्द्रादिसुरार्चितः। महारथो महावेगो मणिरत्नविभूषितः। मेषनीचो महाघोरो महाशौर्यमनुप्रियः। महादीर्घो महाग्रासो महदैश्वर्यदायकः। महाशुष्को महारौद्रो मुक्तिमार्गप्रदर्शकः। मकरकुम्भाधिपश्चैव मृकुण्डतनयाचितः। मन्त्राधिष्ठानरूपश्च मल्लिकाकुसुमप्रियः। महामन्त्रस्वरूपश्च महायन्त्रस्थितस्तथा। महाप्रकाशदिव्यात्मा महादेवप्रियस्तथा। महाबलिसमाराध्यो महर्षिगणपूजितः। मन्दचारी महामायी माशदानप्रियस्तथा। माशोदनप्रीतचित्तो महाशक्तिर्महागुणः। यशस्करो योगदाता यज्ञाङ्गोऽपि युगन्धरः। योगी योग्यश्च याम्यश्च योगरूपे युगाधिपः। यज्ञभृद्यजमानश्च योगो योगविदाम्बरः। यक्षराक्षसवेताळकूष्माण्डादिप्रपूजितः। यमप्रत्यधिदेवश्च युगपद्भोगदायकः। योगप्रियो योगयुक्तो यज्ञरूपो युगान्तकृत्। रघुवंशसमाराध्यो रौद्रो रौद्राकृतिस्तथा। रघुनन्दनसल्लापो रघुप्रोक्तजपप्रियः। रौद्ररूपी रथारूढो राघवेष्टवरप्रदः। रथे रौद्राधिकारी च राघवेण समर्चितः। रोषात् सर्वस्वहारी च राघवेण सुपूजितः। राशिद्वयाधिपश्चैव रघुभिः परिपूजितः। राजभूपाकरश्चैव राजराजेन्द्रवन्दितः। रत्नकेयूरभूषाढ्यो रमानन्दनवन्दितः। रघुपौरुषसन्तुष्टो रघुस्तोत्रबहुप्रियः। रघुवंशनृपैः पूज्यो रणन्मञ्जीरनूपुरः। रविनन्दन राजेन्द्रो रघुवंशप्रियस्तथा। लोहजप्रतिमादानप्रियो लावण्यविग्रहः। लोकचूडामणिश्चैव लक्ष्मीवाणीस्तुतिप्रियः। लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः। लोकाध्यक्षो लोकवन्द्यो लक्ष्मणाग्रजपूजितः। वेदवेद्यो वज्रदेहो वज्राङ्कुशधरस्तथा। विश्ववन्द्यो विरूपाक्षो विमलाङ्गविराजितः। विश्वस्थो वायसारूढो विशेषसुखकारकः। विश्वरूपी विश्वगोप्ता विभावसुतस्तथा। विप्रप्रियो विप्ररूपो विप्राराधनतत्परः। विशालनेत्रो विशिखो विप्रदानबहुप्रियः। विश्वसृष्टिसमुद्भूतो वैश्वानरसमुद्युतिः। विष्णुर्विरिञ्चेर्विश्वेशो विश्वकर्ता विशाम्पतिः। विराडाधारचक्रस्थो विश्वभुक् विश्वभावनः। विश्वव्यापारहेतुश्च वक्रक्रूरविवर्जितः। विश्वोद्भवो विश्वकर्मा विश्वसृष्टिविनायकः। विश्वमूलनिवासी च विश्वचित्रविधायकः। विश्वाधारविलासी च व्यासेन कृतपूजितः। विभीषणेष्टवरदो वाञ्छितार्थप्रदायकः। विभीषणः समाराध्यो विशेषसुखदायकः। विषमव्ययाष्टजन्मस्थोऽप्येकादशफलप्रदः। वासवात्मज सुप्रेतो वसुदो वासवाचितः। विश्वत्राणैकनिरतो वाङ्मनोतीतविग्रहः। विराण्मन्दिरमूलस्थो बलीमुखसुखप्रदः। विपाशो विगतातङ्को विकल्पपरिवर्जितः। वरिष्ठो वरदो वन्द्यो विचित्राङ्गो विरोचनः। शुष्कोदरशुक्लवपुः शान्तरूपी शनैश्चरः। शोली शरण्यः शान्तश्च शिवायामप्रियङ्करः। शिवभक्तिमतां श्रेष्ठः शूलपाणिः शुचिप्रियः। श्रुतिस्मृतिपुराणज्ञ श्रुतिजालप्रबोधकः। श्रुतिपारगसम्पूज्य श्रुतिश्रवणलोलुपः। श्रुत्यन्तर्गतमर्मज्ञ श्रुत्येष्टवरदायकः। श्रुतिरूपश्रुतिप्रीतः श्रुतीप्सितफलप्रदः। शुचिश्रुतः शान्तमूर्तिः श्रुतिश्रवणकीर्तनः। शमीमूलनिवासी च शमीकृतफलप्रदः। शमीकृतमहाघोरः शरणागतवत्सलः। शमीतरुस्वरूपश्च शिवमन्त्रज्ञमुक्तिदः। शिवागमैकनिलयः शिवमन्त्रजपत्प्रियः। समीपत्रप्रियश्चैव समीपर्णसमर्चितः। शतोपनिषदस्तुत्यः शान्त्यादिगुणभूषितः। शान्त्यादिषड्गुणोपेतः शङ्खवाद्यप्रियस्तथा। श्यामरक्तसितज्योतिःशुद्धपञ्चाक्षरप्रियः। श्रीहालास्यक्षेत्रवासी श्रीमान् शक्तिधरस्तथा। षोडशद्वयसम्पूर्णलक्षणः षण्मुखप्रियः। षड्गुणैश्वर्यसंयुक्तः षडाङ्गवर्णोज्ज्वलः। षडक्षरस्वरूपश्च षट्चक्रोपरि संस्थितः। षोडशे षोडशान्तश्च षट्शक्तिव्यक्तमूर्तिमान्। षड्भावरहितश्चैव षडङ्गश्रुतिपारगः। षट्कोणमध्यनिलयः षट्शास्त्रस्मृतिपारगः। स्वर्णेन्द्रनीलमकुटः सर्वाभीष्टप्रदायकः। सर्वात्मा सर्वदोषघ्नः सर्वगर्वप्रभञ्जनः। समस्तलोकाभयदः सर्वदोषाङ्गनाशकः। समस्तभक्तसुखदः सर्वदोषनिवर्तकः। सर्वनाशक्षमः सौम्यः सर्वक्लेशनिवारकः। सर्वात्मा सर्वदा तुष्टः सर्वपीडानिवारकः। सर्वरूपी सर्वकर्मा सर्वज्ञः सर्वकारकः। सुकृती सुलभश्चैव सर्वाभीष्टफलप्रदः। सूर्यात्मजः सदा तुष्टः सूर्यवंशप्रदीपनः। सप्तद्वीपाधिपश्चैव सुरासुरभयङ्करः। सर्वसंक्षोभारी च सर्वलोकहितङ्करः। सर्वौदार्यस्वभावश्च सन्तोषात् सकलेष्टदः। समस्तऋषिभिः स्तुत्य समस्तगणपावृतः। समस्तगणसंसेव्यः सर्वारिष्टविनाशनः। सर्वसौख्यप्रदाता च सर्वव्याकुलनाशनः। सर्वसंक्षोभहारी च सर्वारिष्टफलप्रदः। सर्वव्याधिप्रशमनः सर्वमृत्युनिवारकः। सर्वानुकूलकारी च सौन्दर्यमृदुभाषितः। सौराष्ट्रदेशोद्भवश्च स्वक्षेत्रेष्टवरप्रदः। सोमयाजिसमाराध्यः सीताभीष्टवरप्रदः। सुखासनोपविष्टश्च सत्यपीडानिवारकः। सौदामनी सन्निभश्च सर्वानुल्लङ्घ्य शासनः। सूर्यमण्डलसञ्चारी संहारास्त्रनियोजितः। सर्वलोकक्षयकरः सर्वारिष्टविधायकः। सर्वव्याकुलकारी च सहस्रजपसुप्रियः। सुखासनोपविष्टश्च संहारास्त्रप्रदर्शितः। सर्वालङ्कारसंयुक्तकृष्णगोदानसुप्रियः। सुप्रसन्नः सुरश्रेष्ठः सघोषः सुखदः सुहृत्। सिद्धार्थः सिद्धसङ्कल्पः सर्वज्ञः सर्वदः सुखी। सुग्रीवः सुधृतिः सारः सुकुमारः सुलोचनः। सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः। हरिश्चन्द्रसमाराध्यो हेयोपादेयवज्जितः। हरिश्चन्द्रेष्टवरदो हंसमन्त्रादिसंस्तुतः। हंसवाहसमाराध्यो हंसवाहवरप्रदः। हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः। हिरण्यवर्णो हितक्रुद्धशदो हेमभूषणः। हविर्होता हंसगतिर्हंसमन्त्रादिसंस्तुतः। हनुमदच्युतपदो हलधृत्पूजितः सदा। क्षेमदक्षेमकृत्क्षेम्यक्षेत्रज्ञक्षामवज्जितः। क्षुद्रघ्नक्षान्तिदक्षेमक्षितिभूषक्षमाश्रयः। क्षमाधरक्षयद्वारो नाम्नामष्टसहस्रकम्। वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति। तस्मात् सर्वप्रयत्नेन नियमेन जपेत् सुधेः। इति श्रीशनैश्चरसहस्रनामस्तोत्रम्।